Shivananda Lahari from 36th shloka. Bhakto bhakti gunavrute mudamruta purne prasanne manah kumbhe samba tavangri pallavayugam. We have to chant this 1.5 line without taking breath in the middle. Bhakto bhakti gunavrute mudamruta purne prasanne manah kumbhe samba tavangri pallavayugam. Bhakto bhakti gunavrute mudamruta purne prasanne manah kumbhe samba tavangri pallavayugam. Samsthapya samvit phalam Sattvam mantra mudira yannija shariragara shuddhim vahan. We have to chant this line without taking breath in the middle. Sattvam mantra mudira yannija shariragara shuddhim vahan. Sattvam mantra mudira yannija shariragara shuddhim vahan. Punyaham prakatikaromi ruchiram. Punyaham prakatikaromi ruchiram. Kalyanamapadayan. Punyaham prakatikaromi ruchiram. Kalyanamapadayan. Bhakto bhakti gunavrute mudamruta purne prasanne manah kumbhe samba tavangri pallavayugam. Samsthapya samvit phalam Sattvam mantra mudirayanne jajariragara shuddhim vahan. Punyaham prakatikaromi ruchiram kalyanamapadayan. Bhakto bhakti gunavrute mudamruta purne prasanne manah kumbhe samba tavangri pallavayugam. Samsthapya samvit phalam Sattvam mantra mudira yannija shariragara shuddhim vahan. Punyaham prakatikaromi ruchiram kalyanamapadayan. Next. Amnayam buddhimadarena Amnayam buddhimadarena Sumana sangha samudyanmano manthanam Dudha bhakti rajju sahitam. Here also we have to chant 1.5 line without taking breath in the middle. Let us practice. Amnayam buddhimadarena sumanasangha samudyanmano manthanam drudha bhaktirajju sahitam. Amnayam buddhimadarena sumanasangha samudyanmano manthanam drudha bhaktirajju sahitam. Krutva machitva tataha
कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता चिन्तामणिं धीमता सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते. We have to chant this line without taking breath in the middle. Nityanandasudha निरन्तररमा सौभाग्यमातन्वते. नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते. आम्नायाम्बुधिमादरेण सुमनः सङ्घासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते. आम्नायाम्बुधिमादरेण सुमनः सङ्घासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते. नेक्स्ट. प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्न शिवः. We have to chant this line without taking breath in the middle. Let us practice. प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्न शिवः. प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्न शिवः. सोमसद्गणसेवितो मृगधरः सोमसद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः पूर्णस्तमोमोचकः. सोमसद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः. चेतः पुष्करलक्षितो भवति चेत् चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः आनन्दपाथो निधिः. चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः. प्रागल्भ्येन विजृम्भते सुमनसां प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते वृत्तिस्तदा जायते. प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा
वृत्तिस्तदा जायते। प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः। चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते। प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः। चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते। नेक्स्ट। धर्मो मे चतुरङ्घ्रिकः सुचरितः धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम् पापं विनाशं गतम्। धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम्। कामक्रोधमदादयो विगलिताः कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः कालाः सुखाविष्कृताः। कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः। ज्ञानानन्दमहौषधि सुफलिता ज्ञानानन्दमहौषधि सुफलिता कैवल्यनाथे सदा कैवल्यनाथे सदा। ज्ञानानन्दमहौषधि सुफलिता कैवल्यनाथे सदा। मान्ये मानसपुण्डरीकनगरे मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते राजावतंसे स्थिते। मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते। धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम्। कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः। ज्ञानानन्दमहौषधि सुफलिता कैवल्यनाथे सदा। मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते। धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम्। कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः। ज्ञानानन्दमहौषधि सुफलिता कैवल्यनाथे सदा। मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते। नेक्स्ट। धीयन्त्रेण वचो घटेन
कविताकुल्योपकुल्याक्रमैः. We have to chant this line without taking breath in the middle. धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः. धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः. आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः. This line also we have to chant without taking breath in the middle. Let us practice. आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः. आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः. हृत्केदारयुताश्च भक्तिकलमाः. हृत्केदारयुताश्च भक्तिकलमाः. साफल्यमातन्वते. साफल्यमातन्वते. हृत्केदारयुताश्च भक्तिकलमाः. साफल्यमातन्वते. दुर्भिक्षान् मम सेवकस्य भगवन्. दुर्भिक्षान् मम सेवकस्य भगवन्. विश्वेशभीतिः कुतः. विश्वेशभीतिः कुतः. दुर्भिक्षान् मम सेवकस्य भगवन्. विश्वेशभीतिः कुतः. धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः. आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः. हृत्केदारयुताश्च भक्तिकलमाः. साफल्यमातन्वते. दुर्भिक्षान् मम सेवकस्य भगवन्. विश्वेशभीतिः कुतः. धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः. आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः. हृत्केदारयुताश्च भक्तिकलमाः. साफल्यमातन्वते. दुर्भिक्षान् मम सेवकस्य भगवन्. विश्वेशभीतिः कुतः. Let us practice once. भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम्. सत्वं मन्त्रमुदीरयन्निजशरीरागार शुद्धिं वहन्. पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन्. आम्नायाम्बुधिमादरेण सुमनः सङ्घाः समुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः. सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां. नित्यानन्दसुधा निरन्तररमा सौभाग्यमातन्वते. प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः. सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः. चेतः
पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविता कुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्भोराशिदिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान्मम सेवकस्य भगवन् विश्वेशभीतिः कुतः।